नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती। आदौ प्रमुखाः वार्ताः। ന്യൂസ് ഹെഡ്ലൈൻസ് brought to you by കേരളത്തിന്റെ സ്വന്തം ബാങ്ക് കേരള ഗ്രാമീണ ബാങ്ക്. बंगालं युद्धक्षेत्रं कर्तुं परियोजना। तृणमूल जिहादी शक्तयः भाजपा नेतारं लक्ष्यं करोति इति सूचना। बसीर्घटे भाजपा नेतॄणाम् उपरि अक्रमकारिणः गोलिकास्त्रं कृतवन्तः। चन्द्रनाथरथस्य हत्यायाः अनन्तरं प्रवृत्ता घटना भवति एषा। घटनायाम् अभिषेक बैनर्जी इत्यस्य सहभागित्वम् अन्वेषणीयमिति भाजपा। बिहारे मन्त्रिमण्डलविस्तारः। सम्राट् चौधरी सर्वकारस्य भागमभवत्। 31 सदस्याः सन्ति। नितीशकुमारस्य पुत्रः निशान्त् कुमारः अपि मन्त्रिमण्डले अन्तर्भवति। नरेन्द्रमोदी अमित शाह च शपथग्रहणसमारोहे उपस्थितौ आस्ताम्। तमिळकदेशे सस्पेन्स् कालः। टीवीके विभागाय सीपीआई इत्यस्य समर्थनमपि। सर्वकाररूपीकरणं न अभवत्। यत्नम् अनुवर्तनं कृत्वा विजयः। राज्यपालेन साकं मेलनम् अभवत्। मुख्यमन्त्री कः भविष्येत्? निर्णयं राष्ट्रीय नेतृत्वविभागाय दत्त्वा विधानसभा सदस्याः मल्लिकार्जुन खर्गे इत्यस्मै दायित्वं। मुख्यसचिवस्थानं नास्ति चेत् किमपि नापेक्षितमिति वीटी सतीशः। सदस्यान् प्रत्येकं निरीक्षितुम् एआईसीसी निरीक्षकाः अपि। अन्ते भयं त्यक्त्वा नेतारः। पिणराई विजयोपरि प्रश्नं कृत्वा एल्डीएफ नेतृमेलनं। राजनैतिकरङ्गे प्रत्याघातमिव तस्य धार्ष्ट्यं दम्भः च। इतः परं व्यक्तिवादं न। पिणराई विपक्षदलनेता न भवेत् इति घटकदल सदस्याः। वार्ताः विस्तरेण। भारतस्य सैनिकचरित्रपुटे सुवर्णभागैव विराजते वास्तविकतया ऑपरेशन सिन्दूर अभियोगः। अभियोगस्य प्रथमवार्षिक आघोषस्य भागतया जम्मूकश्मीरे विपुलरीत्या स्मृतिकार्याणि आयोजितानि सन्ति। उधम्पुरे रङ्गोलीं विरच्य आसीत् सैनिकेभ्यः स्वागतसत्कारः। वार्षिकाघोषस्य भागतया गुरेज सेक्टर स्थाने रक्षासज्जनं कर्कशं कृतमस्ति। षड्विंशत्युत्तर-द्विसहस्रतमवर्षस्य एप्रिल् 22 दिनाङ्कः पहल्गामाय कम्पितनिमेषः। किन्तु तस्मिन् दिने रात्रौ दहलीस्थ सौत् ब्लॉक् स्थाने रात्रेः निशब्दतायां शक्तेः प्रतिरोधस्य प्रत्युत्तरसज्जनमेव संविरचयत्। गृहमन्त्रिणः अमित शाह इत्यस्य तथा रक्षामन्त्री राजनाथ सिंह इत्यस्य साक्षात् अस्माकं राष्ट्रसेवकस्य प्रधानमन्त्रिणः सान्निध्ये होरापरिधौ प्रचलति चर्चायाम् अन्तिमनिर्णयः। इतः परं प्रतिरोधं नैव संहरणमेव। हिमवल्शृङ्गे भारतेन विरचित जैत्रपर्यटनाय आद्यवार्षिकम्। पहल्गामस्थ सामान्यजनानां कृते उचितं प्रत्युत्तरमिव सीमाप्रान्तान् उल्लङ्घ्य भारतात् गतविक्षेपण्य शत्रोः निद्राभञ्जनं कृतः रात्रिः। केवलम् एकसैनिकक्रमं नासीत् वास्तविकतया ऑपरेशन सिन्दूर। भारतस्य शस्त्रभूमौ नवीनरीत्या सुसज्जीकृतवैज्ञानिकशास्त्राणि उपयुज्य कृतमहायागः आसीत् अभियोगो अयं। गगनविस्मयमिव भारतस्य सेनाव्याघ्राणाम् अग्निशरैः साङ्केतिकपूर्णतां प्रति।
मे मासस्य 7 दिनाङ्कः रात्रौ 11:15 आभारतं निद्रादि किन्तु सीमास्थाने वज्रप्रहारः आरब्धः। ऑपरेशन सिन्दूर आरब्धः। भारतीयव्योमसेनायाः 11 राफेल् व्योमयानानि शत्रोः रडार् दर्शनम् अतिक्रम्य सीमाक्षेत्रम् उल्लङ्घितः। इतिहासे प्रथमतया इण्डिया ब्रह्मोस् विक्षेपिण्य साक्षात् तत्रत्य आतङ्ककेन्द्राणाम् उपरि वर्षयत्। जैशे मुहम्मद् इत्यस्य लष्करी कमाण्ड् केन्द्राणि भस्मीकृतानि। शत्रुपक्षात् शताधिकाः आतङ्कवादिनः मृताः इति वार्तांशान् बहिरागतकाले विश्वं भारतस्य प्रहारशेषिं दृष्ट्वा चकितः। ऑपरेशन सिन्दूर इति रणनीतिं वैश्विकरीत्या उत्कृष्टसैनिकप्रयुद्धमिति नामधेयं कृतात् पृष्टौ तत्र उपयुक्तवैज्ञानिकता एव। रफाल् द्वारा विक्षेपित स्काल्प् मिसैल् 500 किलोमीटर् दूरे वर्तित आतङ्कवादीनपि चयनं कृत्वा मारितवन्तः। गगनविस्मयमिव आकाशे प्रवृत्तयुद्धे भारतं नीतिशक्तिः मीट्यूर् मिसैल् विभागः द्वारा आसीत्। ऑपरेशन सिन्दूर केवलं भारतस्य सर्जिकल् स्ट्रैक् नासीत्। तदतिरिच्य भारतं स्वीयरीत्या विपुलीकृत इण्टिग्रेटेड् बैटल् ग्रुप् प्रथमतया परीक्षितरणदौत्यमासीत्। उपग्रहसहायेन कृत्यतया कृताक्रमणं सैबर् युद्धक्रमः सर्वम् एकत्र द्रष्टुं शक्नोति स्म। तावत् कृत्यतया प्रतिरोधित भारतस्य उत्कृष्टं प्रत्युत्तरम्। एवं भारतस्य सैनिकशक्तिविन्यसनं सामान्यतया 270 होरापरिधौ सीमास्थानेषु आधिपत्यं विरचयत्। आक्रमणात् पश्चात् पाकिस्तान् राष्ट्रान्तरसाम्राज्यस्य पुरतः रोदितः। किन्तु साक्षिता प्रामाणिकद्वारा भारतम् उचितं प्रत्युत्तरम् अददात्। कार्यकरणं वास्तविकतया प्रत्याक्रमणं नासीत्, प्रतिरोधमासीत्। भारतोपरि आगत प्रत्येक आक्रमणे अपि प्रत्येकजनानां कृते अपि इतिहासप्रश्नं करिष्यति इत्यस्य प्रामाणिकता एव रणनीति इयं। प्रत्येकभारतीयाः अपि राष्ट्रं तिष्ठेत् इत्यस्य प्रामाणिकतया। भारताम्बायाः सिन्दूरस्य परिरक्षणगौरवता प्रामाणिकता। वर्षात् परमपि सीमाप्रान्तौ व्यापितशान्तेः प्रामाणिकता। तदेव अस्माकं कृते ऑपरेशन सिन्दूर। काले अस्मिन् अस्माकं पक्षादपि भारतस्य प्रत्येकसेनाविभागाय तथा प्रत्येकसैनिकाय अपि अस्माकं वन्दनं। वन्दे मातृभुवं वन्दे, वन्दे जगदाम्बां वन्दे, वन्दे भारतमातरं। वार्तादलं जनम्। पूर्वसज्जतां विना प्रशिक्षणं विना स्पार्क् व्यवस्थायाः कार्यान्वयनम् इत्यतः तिरुवितांकूरस्थ देवस्वं कर्मचारिणां देयवेतनदाने महती अलम्भावः। मासस्य प्रथमदिनाङ्के दीयमानवेतनदानं सप्ताहात् परमपि मन्दिरकर्मचारिणः कृते न प्राप्स्यन्ति। अतः प्रबलप्रतिषेधमेव प्रचलन्ति कर्मचारिणां मध्ये। वृत्तांशान् प्रति കേരളരാജ്യെ രാജ്യസർവകാര്യ ഉദ്യോഗസ്ഥാനാം വേതനവിതരണം ഔദ്യോഗിക ജീവിതസംബന്ധിനി സേവനകാര്യാണാം ച സമഗ്രശേഖരണായ സञ्चालनाय च കേരള സ്റ്റേറ്റ് IT മിഷൻ द्वारा विनिर्मितम् ഓൺലൈൻ സേവന സുവിधा भवति स्पार्क्। प्रगतसर्वकारस्य प्रशासनकाले देवस्वं समित्यां च सुविधेयं प्रकल्पनाय प्रयत्नं प्रवृत्तं। किन्तु सञ्चालने मन्दगति जाता इत्यतः स्पार्क् सञ्चालनाय उद्योगस्थेभ्यः परिशीलनं नोपलब्धम्। पूर्वसिद्धतायां च व्यतिक्रमः प्रवृत्तः। समये एव एप्रिल् मासस्य वेतनं स्पार्क् द्वारा प्रदानाय निर्णयं स्वीकरोत् देवस्वं समिति। निर्णयेन बृहती प्रतिसन्धि अजायत। प्रथमदिनाङ्के लभ्यमानवेतनं एटुमानूर् प्रभृतिषु गणेषु नोपलब्धम्। उद्योगस्थानां प्रतिषेधं प्रवृत्ते साहचर्ये समस्यापरिहारम् अविलम्बं करिष्यति इति देवस्वं समिति कथयति चेदपि वेतनप्रदानस्य तिथिविषये स्पष्टता नास्ति। स्पार्क् उपयोगाय परिशीलनस्य अभावे भविष्यमासे च प्रतिसन्धि भवितुमर्हति। वार्तादलं जनम्। पश्चिमवङ्गदेशे द्रोहं विरचितुं तृणमूल कांग्रेस् दलीयानां यत्नः। बीजेपी सदस्यस्य मृत्योः प्रतिषेधं वर्धितम्। इतर भाजपा नेतृजनाय अपि परीक्षितिं प्राप्तः अस्ति। पूर्वनिर्धारितमृत्युः आसीत् इति वार्तांशः। घटनासम्बन्धी अभिषेक बैनर्जी इत्यस्य भागित्वम् अन्वेषणीयमिति सुवेन् अधिकारी अवदत्।
लेबनस्थ बेयरूट् स्थाने पुनः गासा स्थाने च शक्तियुक्तरीत्या आक्रमणं कृत्वा इस्रायेलः लेबनस्थ हिस्बुल्ला शक्तिकेन्द्रे आसीत् आक्रमणं गासास्थाने प्रचलित आक्रमणे हमास् नेता खलील अल् हय्य इत्यस्य पुत्रः परीक्षतिं प्राप्तः हिस्बुल्ला संघस्य रद्वन् सेनायाः उपरि अतिशुक्तम् आक्रमणं कृतः इति इस्रायेलस्य प्रधानमन्त्री बेञ्जमिन् नेतन्याहु घोषितवान् गतदिने एकः सैनिकः इस्रायेलस्य रक्षाव्यवस्थानुसृतम् आक्रमणं कृतवन्तः आसीत् एप्रिल् मासस्य 16 दिनाङ्कात् आरभ्य गोलिका अस्त्राणि रासख्यापनस्य अनन्तरं लेबनन् देशं प्रति इस्रायेल् देशस्य प्रथम आक्रमणमेव प्रवर्तमासीत् हिस्बुल्ला संघस्य राद्वान् सेनाकेन्द्रे प्रचलित आक्रमणे सैनिकसेनापति मृतः अस्ति परन्तु इस्रायेल् देशेन अपि एतद् आक्रमणम् एतावता न स्थिरीकृतमस्ति वार्ता संस्कृतम् अत्र सम्बध्यते अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां शुभं भूयात्।